वीरवान् पुरुजित कुन्ति भोजश्च शैव्यश्च नरपुङ्गव युधामन्युश्च विक्रान्त उत्तमौजश्च वीरवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु वसिष्ठाय तानि बोधयुत्तमम् नायकामं सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समुतिञ्जय अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रहराः सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्वदिमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयेन हर्षं कुरुवृद्धः पितामहः सिंहनादविनुद्ध शङ्खं ददमो प्रतापवान् तथा शङ्खश्च भैर्यश्च पणवानः गोमुखः सहसैवाभ्यहनयन्तः स शब्दस्तु मूलो